अयास इत्ययासः अत्राहात्रात्राह तत्तदहात्रात्राह तत् अह तत्तदहाह तदुरुगायस्योरुगायस्य तदहाह तदुरुगायस्य तदुरुगायस्योरुगायस्य तत्तदुरुगायस्य विष्णोर्विष्णोरुगायस्य तत्तदुरुगायस्य विष्णोः उरुगायस्य विष्णोर्विष्णोरुगायस्योरुगायस्य विष्णोः परमं परमं विष्णोरुगायस्योरुगायस्य विष्णोः परमम् उरुगायस्येत्युरुगायस्य विष्णोः परमं परमं विष्णोर्विष्णोः परमं पदं पदं परमं विष्णोः परमं पदम् परमं पदं पदं परमं परमं पदमवाव पदं परमं परमं पदमवाव पदं पदमवभाति भात्यव पदं पदमवभाति अवभाति भात्यवावभाति भूरेर्भूरेर्भात्यवाव भाति भूरेः भाति भूरेर्भूरेर्भाति भाति भूरेः भूरेरिति भूरेः त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन्नो तदस्य प्रियमभिपाथोऽस्याम्।